श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्दा गोविन्द। दशकं 36 परशुरामचरितम्। अत्रेः पुत्रतया पुरा त्वम् अनसूयायां हि दत्ताभिधो जातः शिष्यनिबन्धतन्द्रितमनाः स्वस्थश्चरन् कान्तया दृष्टो भक्ततमेन हेहयमहीपालेन तस्मै वरान् अष्टैश्वर्यमुखान् प्रदाय ददिथ स्वेनैव चान्ते वधम्। सत्यं कर्तुमथार्जुनस्य च वरं तत्शक्तिमात्रानतं ब्रह्मद्वेषितदाखिलं नृपकुलं हन्तुं च भूमेर्भरम्। सञ्जातो जमदग्नितो भृगुकुले त्वं रेणुकायां हरे रामो नाम तदात्मजेष्ववरजः पित्रोरधाः सम्मदम्। लब्धाम्नाय गणश्चतुर्दशवयाः गन्धर्वराजे मनाग आसक्तां किल मातरं प्रतिपितुः क्रोधाकुलस्याज्ञया ताताज्ञादिगसोदरैः सममिमां छित्त्वाथ शान्तात् पितुः तेषां जीवनयोगमापिथ वरं माता च ते दाद्वरान्। पित्रा मातृमुदेस्तवाहृत वियद्धेनोर्निजादाश्रमात् प्रस्थायाथ भृगोर्गिरा हिमगिरौ आराध्य गौरीपतिं लब्ध्वा तत्परशुं तदुक्तदनुजच्छेदी महास्त्रादिकं प्राप्तो मित्रमथाकृतव्रणमुनिं प्राप्यागमः स्वाश्रमम्। आखेटोपगतोऽर्जुनः सुरगवी सम्प्राप्तसम्पद्गणैः त्वत्पित्रा परिपूजितः पुरगतो दुर्मन्त्रिवाचा पुनः गां क्रेतुं सचिवं न्ययुङ्क्तकुधियां तेनापि रुन्धन्मुनिः प्राणक्षेप सरोषगोहत चमूचक्रेण वत्सो हृतः। शुक्रोज्जीवित तातवाक्य चलितक्रोधोऽथ सख्या समं बिभ्रद्ध्यात महोदरोपनिहितं चापं कुठारं शरान् आरूढ सह वाहयन्द्रिकरथं माहिष्मतीम् आविशन् वाग्भिर्वत्समदाशुषि क्षितिपतौ सम्प्रास्तुथा सङ्गरम्। पुत्राणाम् अयुतेन सप्तदशभिः चाक्षौहिणीभिर्महासेनानीभिरनेकमित्र निवहैः व्याजृम्भितायोधनः सद्यस्त्वत्ककुठारबाणविदलन् निःशेषसैन्योत्करो भीतिप्रद्रुतनष्टशिष्टतनयः त्वाम् आपतत् हेहयः। लीलावारिद नर्मदा जलवलल्लङ्घेश गर्वापः श्रीमद्बाहु सहस्रमुक्त बहुशस्त्रास्त्रं निरुन्धन्नमुं चक्रे त्वय्यथ वैष्णवेऽपि विफले बुद्ध्वा हरिं त्वां मुदा ध्यायन्तं छितसर्वदोषमवधीः सोगात् परं ते पदम्। भूयो मर्षिद हेहयात्मजगणैः ताते हते रेणुकाम् आघ्नानां हृदयं निरीक्ष्य बहुशो घोरां प्रतिज्ञां वहन् ध्यानानीत रथायुधस्त्वमकृता विप्रद्रुहः क्षत्रियान् दिक्चक्रेषु कुठारयन् विशिखयन् निःक्षत्रियां मेदिनीं तातोज्जीवनकृन्नृपालककुलं त्रिसप्तकृत्वो जयन् सन्तर्प्याथ
समन्दपञ्चकमहारक्तह्रदौघे पितॄन् यज्ञेक्ष्मामपि काश्यपादिषु दिशन् साल्वेन युध्यन् पुनः कृष्णो मुं निहनिष्यतीति शमितो युद्धात् कुमारैर्भवान् न्यस्यास्त्राणि महेन्द्रभूभृति तपस्तन्वन् पुनर्मज्जितां गोकर्णावधिसागरेण धरणीं दृष्ट्वार्थितस्तापसैः ध्याते श्वासधृतानलास्त्रचकितं सिन्धुं स्रुवक्षेपणात् उत्सार्योद्धृतकेरलो भृगुपते वातेश संरक्ष माम्. सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्दा.